अस्याजरा आसः अजरा आसो दमाम् दमामरित्राः हरित्रा अच्छद्धूः मासः अच्छद्धूः मासो अग्नयाः अच्छद्धूः मास इत्यच्छत् धूः मासः अग्नयः पावकाः पावका इति पावकाः श्रीशयस्वात्रासाः स्वात्रासो भुरण्यवाः भुरण्यवो वनर्षदाः वनर्षदो वायवाः अनसद इति वनसदाः वायवो न सोमाः सोमा इति सोमाः हरयो धूमके एकवः धूमके एतवो वातजूताः धूमके एतव इति धूम केतवः वातजूता उप वातजूता इति वातजूताः उपद्यवी यवीति द्यवी यदन्ते पृथाक् पृथागग्नयाः अग्नय इत्यग्नयाः यजानः नो मित्रावरुणा मित्रावरुणा यजा यजा देवान् देवामृतम् ऋतम् बृहत् बृहदिति बृहत् अग्ने यक्षि यक्षिस्वम् स्वन्दमम् दममिति दमम् द्वे विरूपे द्वे इति द्वे विरूपे चरतः विरूपे इति विरूपे चरतः स्वर्थे स्वर्थे अन्यान्याः स्वर्थे इति सु अर्थे अन्यान्याः वत्सम् अन्यान्येत्यन्या अन्या वत्समुप उपधापयेते धावयेते इति धावयेते हरिरन्यस्याम् अन्यस्याम् भवति भवति स्वधावाम् स्वधावाम् शुक्रः स्वधावानिति स्वधावाम् शुक्र अन्यस्याम् अन्यस्याम् ददृशे ददृशे सुवर्चाः सुवर्चा इति सुवर्चाः त्रीणि सता सता त्री त्रिसहस्राणि सहस्राण्यग्निम् अग्निम् त्रिंशत् त्रिंशच्च च देवाः देवा नव नव च चासपर्यन् असपर्यन्नित्यसपर्यन् औक्षन् घृतैः घृतैरस्त्रीणन् अस्त्रीणन् बर्हिः बर्हिरस्मै अस्मात् आदित् युद्धोतारम् ओतारणी न्यसादयन्त असादयन्तेत्यसादयन्त अग्निर्वृत्राणि वृत्राणि जङ्घनत् जङ्घनद्रविणस्युः द्रविणस्युर्विपन्यया विपन्ययेति विपन्यया समिद्धः शुक्रः समिद्ध इति संयुद्धः शुक्रः आहूतः आहूत इत्याहूतः विश्वे विस्सोम्यम् सोम्यम् मधु मध्वग्नेः अग्न इन्द्रेण इन्द्रेण वायुनाः वायुनेति वायुनाः पिबामित्रस्य मित्रस्य धामभिः धामभिरिति धामभिः आयते यदिषे इषे नृपतिम् नृपतिम् तेजाः नृपतिमिति नृपतिम् तेज आनट् आनट् शुचि शुचिरेताः तेतो निषिक्तम् निषिक्तम् द्यौः निषिक्तमिति निषिक्तम् द्यौरभीके अभीक इत्यभीके अग्निःशब्धम् शब्दमनवद्यम् अनवद्ययुवानम् युवानग्रस्वाध्यम् स्वाध्यम् जनयत् स्वाध्यमिति सु आद्यम् जनयत् सोदयत् सोदयच्च चेति च अग्ने श्रद्धा श्रद्धमहते महते सौभागाय सौभागाय तव तवद्युम्नानि युम्नान्युत्तमानि उत्तमानि सन्तु उत्तमानि इत्युत् तमानि सन्तीति सन्तु सञ्जास्पत्यम् यास्पत्यां श्रियम् जाः पत्यमिति जाः
पत्यम् सुयममाग्रेणुष्वा सुयममिति सुयमम् आग्रेणुष्वा कृणुष्व शत्रुयताम् शत्रुयतामभि शत्रुयतामिति शत्रुयताम् अभितिष्ठा तिष्ठा महाग्नेसि महाग्नेसीति महाग्नेसि त्वाम् हि इमन्द्रताम् मन्द्रतामम् मन्द्रताममर्कशोकैः मन्द्रताममिति मन्द्रतामम् अर्कशोकैरवृमहे अर्कशोकैरित्यर्कशोकैः अवृमहे मही महीनः न श्रोषि श्रोष्यग्ने अग्न इत्यग्ने इन्द्रन्ना न त्वा शवसा शवसा देवता देवता वायुम् वायुम् प्रीणन्ति प्रणन्ति राधसा राधसा नृतमाः नृतमा इति नृतमाः त्वे अग्ने त्वे इति त्वे अग्ने स्वाहुता स्वाहुतप्रियासाः स्वाहुतेति सु आहुता प्रियासः सन्तु सन्तु सूरयाः सूरयैति सूरयाः यन्तारो ये ये मघवानः मघवानो जनानाम् मघवान इति मघवानः जनानामूर्वाम् ऊर्वान् दयन्त दयन्तगोनाम् गोनामिति गोनाम् श्रुतिश्रुत्कर्ण श्रुत्कर्णवह्नीभिः श्रुत्कर्णेति श्रुत्कर्ण वह्नीभिर्देवैः वह्नीभिरिति वह्निभिः देवैरग्ने अग्ने सयावाभिः सयावाभिरिति सयावाभिः आसीदन्तु सीदन्तु बर्हिषि बर्हिषि मित्रः मित्रो अर्यमा अर्यमा प्रातर्यावाणः प्रातर्यावानो अध्वरम् प्रातर्यावान इति प्रातः यावानः अध्वरमित्यध्वरम् विश्वेषामदीतिः अदीतिर्यज्ञियानाम् यज्ञियानाम् विश्वेषाम् विश्वेषामदीतिः अरीचर्मानुषाणाम् मानुषाणामिति मानुषाणाम् अग्निर्देवानाम् देवानामवाह अव आवृणानः आवृणानः सुमृळीकः आवृणान इत्याह वृणानः सुमृळीको भवतु सुमृळीक इति सुमृळीकः भवतु जातवेदाः जातवेदा इति जातवेदाः महो अग्ने अग्ने समिधानस्य समिधानस्य शर्मणि समिधानस्येति संविधानस्य शर्मण्यनागाः अनागामित्रे मित्रे वरुणे वरुणे स्वस्तये स्वस्तये इति स्वस्तये श्रेष्ठे श्याम श्याम सवितुः सवितुः सवीमनि सवीमनि तद् तद्देवानाम् देवानामवाह अवो अद्य अद्य वृणीमहे वृणीमह इति वृणीमहे आपश्चित् चित्विप्युः पिप्युस्तर्याः स्तर्यो न गावाः गावो नक्षन् नक्षन् ऋतम् ऋतञ्जरिताराः जरितारस्ते त इन्द्रा इन्द्रेति इन्द्रा याहि वायुः वायन्न न नियुताः नियुतो नः नियुत इति नियुताः नो अच्छा अच्छा त्वम् त्वाम् हि धीभिः धीभिर्दयसे दयसेवि विवाजान् वाजानिति वाजान् गाव उप उपावत अवतावतम् अवतम् मही मही यज्ञस्य मही इति मही यज्ञस्य रप्सुदा रप्सुदेति रप्सुदा गुहाकन्ना कन्ना हिरण्यया हिरण्ययेति हिरण्यया यदद्या अद्य सूरे सूर उदीते उदिते नागाः उदीत इत्युत् ईते अनागामित्रः
मित्रो अर्यमा अर्यमेश्यर्यमा सुवाती सविता सविता भगाः भगयति भगाः आसुते सुते सिञ्चत सिञ्चत श्रियम् श्रियाम् रोदस्योः रोदस्योरभिश्रियम् अभिश्रियमित्यभिश्रियम् तसा दधीता दधीत वृषभम् वृषभमिति वृषभम् आतिष्ठन् तम् परि आतिष्ठन्तमित्यातिष्ठन्तम् परि विश्वे विश्वे अभूषन् अभूषन् श्रियाः श्रियो वसानः वसानश्चरति चरति स्वरोचिः स्वरोचिरिति स्वरोचिः महत्तत् तद्विष्णाः विष्णो असुरस्य असुरस्य नाम नामा विश्वरूपः आविश्वरूपः विश्वरूपो अमृतानि विश्वरूप इति विश्वरूपः अमृतानि तस्थौ तस्था इति तस्थौ प्रवाह वो महे महे मन्दमानाय मन्दमानायान्धसः अन्धसोऽर्च अर्चा विश्वानराय विश्वानराय विश्वाभुवे विश्वभुव इति विश्वभुवे इन्द्रस्य यस्य यस्य सुमाखम् सुमाखाम् सहः सुमाखमिति सुमाखम् सहो महि महिश्रवाः श्रवो नृम्णम् नृम्णम् च रोदसी रोदसी सपर्यताः रोदसी इति रोदसी सपर्यत इति सपर्यताः बृहन्निते इति विद्मः विद्म येषाम् येषाम् भूरि भूरि सस्तम् सस्तम् पृथुः पृथुस्वरुः स्वरुति स्वरुः इन्द्रे हि ये हि मत्सि मत्स्यन्धासः अन्धासो विश्वेभिः विश्वेभिः सोमपर्वभिः सोमपर्वभिरिति सोमपर्वभिः महाभिष्टिः अभिष्टिरोजसा ओजसेत्योजसा इन्द्रो वृत्रम् वृत्रमवृणोत् अवृणोत् शब्दनीतिः शब्दनीतिप्रा शब्दनीतिः शब्दनीतिः प्रमायिनाम् मायिनामविनात् अविनाद्वर्पनीतिः वर्पनीतिरिति वर्पनीतिः अहं व्यांसं व्यांसम् उषधके व्यांसमिति वि हांसम् उषधग्वनेषु गणेष्वाभिः आविर्धेनाः धेना अकृणोत् अकृणोद्राम्यानाम् राम्यानामिति राम्यानाम् कुतस्त्वम् त्वमिन्द्र इन्द्रमाहीनः माहीनः सन् सन्नेकाः एको यासि यासि सत्पते सत्पते किम् सत्पतये सत्पते किम् ते तयित्था इच्छेति यत्था सम्पृच्छसे पृच्छसे समराणः समराणः सुभानै समराण इति सम् अराणः सुभानैर्भोजेः भोजेस्तत् तन्नाः नो हरिवः हरिवो यत् हरिव इति हरिवः यत्ते ते अस्मे अस्मे यत्यस्मे आतत् तत्ते त इन्द्रा इन्द्रायवाः आयवः पनन्त पनन्ताभि अभि ये यभूवर्वम् भूवर्वम् गोमन्तम् गोमन्तम् तितृत्सान् गोमन्तमिति गो मन्तम् तितृत्सानिति तितृत्सान् सकृत्स्वै ये सकृत्स्वमिति सकृत् स्वम् ये पूर्वपुत्राम् पूर्वपुत्राम् महीम् पूर्वपुत्रामिति गुरु पुत्राम् महीर्गसहस्रधाराम् सहस्रधाराम् बृहतीम् सहस्रधारामिति सहस्रधाराम् बृहतीम् दुदुक्षन् दुदुक्षन्निति दुदुक्षन् इमान्ते ए धियम् धियम् प्रभारे भरे महः महो महीम् महीमस्य अस्य स्तोत्रे स्तोत्रे धिषणा
द्विषनायत् यत्ते आनजे आनजे इत्यानजे तमुत्सवे उत्सवे च उत्सव इत्युत्सवे च प्रसवे प्रसवे च प्रसव इति प्रसवे च सासहिमिन्द्रम् ससहिमिति ससहिम् इन्द्रम् देवासाः देवासश्शवसा शवसामदन् अमदन्ननु अन्वित्यनु विभ्राड् बृहत् विभ्राडिति विभ्राड् बृहद्वीपतु पिबतु सोम्यम् सोम्यम् मधु मद्वायोः पायद्दधत् दधद्यज्ञपातौ यज्ञपाता अविष्कृतम् यज्ञपाता इति यज्ञ पातौ अविहृतमित्यविहृतम् वातजूतो यः वातजूत इति वात द्यूतः यो अभिरक्षति अभिरक्षति पुनः अभिरक्षति इत्यभिरक्षति पुनः प्रजाः प्रजाः कुपोषा प्रजा इति प्रजाः कुपोषपुरुधा पुरुधा विराजति राजतीति राजति येना पावक पावकचक्षसा चक्षसा मुरण्यन्तम् मुरण्यन्तम् जनाम् जना अनु अन्वित्यनु त्वम् वारुण वरुण पश्यसि पश्यसीति पश्यसि देव्या अध्वर्यु अध्वर्यु आगतम् अध्वर्यु इत्यध्वर्यु आगतम् गताम् रथेन रथेन सूर्यत्वचा सूर्यत्वचे च सूर्यत्वचा मध्वा यज्ञम् यज्ञांसम् समञ्जाथे अञ्जाथे इत्यञ्जाथे आनाः न इलाभिः इलाभिर्विदधे विदधे सुषस्ति सुषस्ति विश्वानरः सुषस्तीति सुषस्ति विश्वानरः सविता सविता देवः देवयेतु ये द्वित्येतु अपि यथा यथा युवानः युवानो मत्सथा मत्सथानः नो विश्वम् विश्वम् जगते जगदभिपित्वे अभिपित्वे मनीषा अभिपित्व इत्यभिपित्वे मनीषेति मनीषा यदद्य अद्यकते कच्चा च वृत्रहन् वृत्रहन्नुतगाः वृत्रहन्निते वृत्र हन् उदगा अभि उदगायित्युत् अगाः अभिसूर्या सूर्येति सूर्या सर्वम् तत् तदिन्द्र इन्द्रते ते वशे वश इति वशे तरणिर्विश्वदर्शतः विश्वदर्शतो ज्योतिष्कृते विश्वदर्शत इति विश्वदर्शतः ज्योतिष्कृदसि ज्योतिष्कृदिति ज्योतिः कृते असि सूर्या सूर्येति सूर्या विश्वमाभासि आभासि भासि रोचनम् रोचनमिति रोचनम् तत्सूर्यस्य सूर्यस्य देवत्वम् देवत्वम् तत् देवत्वमिति देवत्वम् तन्माहित्वम् महित्वम् मध्या महित्वमिति महित्वम् मध्या कर्तोः कर्तोर्वितातम् वितातांसम् वितातमिति वितातम् सञ्जाभार जभारेति जभारा यदेत् इदयुक्ता अयुक्तहरिताः हरितः सधस्थात् सधस्थादात् सधस्थादिति सधस्थात् आद्रात्री रात्रिवासाः वासस्तनुते तनुते सिमस्मै सिमस्मा इति सिमस्मै तन्मित्रस्य मित्रस्य वरुणस्य वरुणस्याभिचक्षे अभिचक्षे सूर्याः अभिचक्ष इत्यभिचक्षे सूर्यो रूपम् रूपम् कृणुते कृणुते द्योः योरुपस्थे उपस्थ इत्युपस्थे अनन्तमन्यत् अन्यद्रुशत् दृशतस्य अस्य पादाः पादकृष्णम्
कृष्णमन्यत् अन्यद्धरिताः हरितस्सं संभरन्ति भरन्तीति भरन्ति बन्महान् महाउकासि असि सूर्या सूर्यवटे बलादित्या आदित्यमहान् महाउकासि असीत्यसि महस्ते ते सतः सतो महिमा महिमा प्रणश्यते प्रणश्यते अग्नादे एव देवमहान् महाउकासि असीत्यसि वट्सूर्या सूर्यस्रवसा स्रवसा महान् महाउकासि असि सत्रा सत्रा देव देवमहान् महाउकासि असीत्यसि मह्ना देवानाम् देवानाम् असुर्याः असुर्यः पुरोहीतः पुरोहीतो विभू पुरोहीत इति पुरः हीतः विभुज्योतिः विभुरिति भू ज्योतिरदाभ्यम् अदाभ्यमित्यदाभ्यम् श्रायन्तैव सूर्यम् श्रायन्त इवेति श्रायन्तः इव सूर्यम् विश्वाः विश्वेति इन्द्रस्य इन्द्रस्य भक्षता भक्षतेति भक्षता वसूनि जाते जाते जनमाने जनमानवोजसा ओजसा प्रति प्रतिभागम् भागन्न दीधिमा दीधिमैति दीधिमा अद्यादेवाः देवा उदीता उदीता सूर्यस्य उदितेत्युत् ईता सूर्यस्य निः निराम्हसः आम्हसपिवृता पिवृता निः निरवद्यात् अवद्यादित्यवद्यात् तन्नाः मित्रः मित्रो वरुणः वरुणो मामहन्ताम् मामहन्तामदीतिः ममहन्तामिति ममहन्ताम् अदीतिः सिन्धुः सिन्धुः पृथिवी पृथिवी उता उत द्यौः द्यौरिति द्यौः आकृष्णेन कृष्णेन रजसा रजसा वर्तमानः वर्तमानो निवेशयन् निवेशयन्नमृतम् निवेशयन्निति निवेशयन् अमृतम् मर्त्यम् मर्त्यम् च चेति च हिरण्ययेन सविता सविता रथेन रथेना देवः आदेवः देवो याति याति भुवनानि भुवनानि पश्यन् पश्यन्निति पश्यन् प्रभावृजे वावृजे सुप्रजाः ववृज इति ववृजे सुप्रजा बर्हिः सुप्रजा इति सुप्रजाः बर्हिरेषाम् येषामाविष्पतीव आविष्पतीव विष्पतीव वीरीते विष्पती इवेति विष्पती इव वीरीटयाते याते इति याते विषामक्तोः अक्तो वृषसाः वृषसः पूर्वभूतौ पूर्वभूतौ वायुः पूर्वभूता इति पूर्वभूतौ वायुः पूषा पूषा स्वस्तये स्वस्तये नियुक्तान् नियुक्तानिति नियुक्तान् इन्द्रवायो बृहस्पतिम् इन्द्रवायो इति इन्द्रवायो बृहस्पतिम् मित्रा मित्राग्निम् अग्निम् पूषणम् पूषणम् भगम् भगमिति भगम् आदित्यान्मारोतम् मारोतम् गणम् गणमिति गणम् वरुणप्राविता प्राविता भूवते प्राविते प्रविता भुवन्मित्रः मित्रो विश्वाभिः विश्वाभिरुतिभिः ऊतिभिरित्युतिभिः करतान्नः न सुराधसः सुराधस इति सुराधसः अधीनः इन्द्र इन्द्रैषाम् येषाम् विष्णोः विष्णोः सजात्यानाम् विष्णो इति विष्णोः सजात्यानामिति स जात्यानाम् इतामरूपः मरुतो अश्विना अश्विनेत्यश्विना अग्न इन्द्र इन्द्रवरुण वरुणमित्र
मित्रदेवाः देवाश्रद्धाः श्रद्धप्रा प्रयन्त यन्तमारुता मारुतोता उत विष्णो विष्णो इति विष्णो उभा नासत्या नासत्या रुद्रः रुद्रो अध अधग्नाः नाः पूषा पूषा भगाः भगः सरस्वती सरस्वती जुषन्ता जुषन्तेति जुषन्ता इन्द्राग्नी मित्रावरुणा इन्द्राग्नी इति इन्द्राग्नी मित्रावरुणादीतिम् अदीतिग्रस्वाहा स्वपृथिवीम् स्वरिचि स्वाहा पृथिवीम् याम् याम् मरुताः मरुतः पर्वतान् पर्वताम् अपः अपैत्यपः हुवे विष्णुम् विष्णुम् पोषणम् पोषणम् ब्रह्माणः ब्रह्मानस्पतिम् पतिम् भगम् भगम् नो सांसम् सांसाम् सवितारम् सवितारमूतये ऊतये इत्यूतये अस्मे रुद्राः अस्मे इत्यस्मे रुद्रा मेहनाः मेहना पर्वतासः पर्वतासो वृत्रहत्ये वृत्रहत्ये भराहूतौ वृत्रहत्य इति वृत्रहत्ये भराहूतौ सजोषाः भराहूता इति भराहूतौ सजोषा इति स जोषाः शांसते सांसते स्तुवते स्तुवते धायी धायी वज्रः वज्र इन्द्रज्येष्ठाः इन्द्रज्येष्ठास्मान् इन्द्रज्येष्ठा इतीन्द्रज्येष्ठाः अस्माम् आवन्तु भवन्तु देवाः देवा इति देवाः अर्वाञ्चो अद्या अद्या भवता भवता यजत्राः यजत्रा आवाः आवाः ओ हार्दि हार्दि भयमानः भयमानो व्ययेयम् व्ययेयमिति व्ययेयम् त्राद्धम् नः नो देवाः देवा निजुराः निजुरो वृकस्य निजुर इति निजुराः वृकस्य त्राद्धम् त्राद्धम् कर्तात् कर्तादवपदाः अवपदो यजत्राः अवपद इत्यवपदाः यजत्रा इति यजत्राः विश्वे देवाः देवा शृणुता शृणुतेमम् इमाम् अवम् अवम् मे मे ये ये अन्तरिक्षे अन्तरिक्षे ये य उप उपद्यवी यविष्ठा स्थेतिष्ठा ये अग्निजिह्वाः अग्निजिह्वा उत अग्निजिह्वा इत्यग्निजिह्वाः उत वाः वा यजत्राः यजत्रा आसद्या आसद्यास्मिन् आसद्येत्या सद्या अस्मिन् बर्हिषि बर्हिषि मादयध्वम् मादयध्वमिति मादयध्वम् देवेभ्यो हि प्रथमम् प्रथमै यज्ञियेभ्यः यज्ञियेभ्यो मृतत्वम् अमृतत्वाम् सुवसि अमृतत्वमित्यमृतत्वम् सुवसि भागम् भागमुत्तमम् उत्तममित्युत् तमम् आदिते इद्दामानम् दामानाम् सवितः सवितर्वी योऽनुषे ओनुषे नूचीना अनुचीना जीविता जीविता मानुषेभ्यः मानुषेभ्यैति मानुषेभ्यः प्रवायुम् वायुमच्छा अच्छा बृहति बृहति मानीषा मनीषा बृहद्रायिम् बृहद्रायिम् विश्ववाहारम् बृहद्रायिमिति बृहत् प्रायिम् विश्ववाहाराम् रथप्राम् विश्ववाहारमिति विश्ववाहारम् रथप्रामिति रथ प्रा युतद्यामानियुताः युतद्यामेति द्युतत् यामा नियुतः पत्यामानः नियुत इति नियुताः पत्यामानः कविः कविः कविम् कविमि यक्षसि यक्षसि प्रयज्यो प्रयज्यो इति प्रयज्यो निद्राम् भुवे भुवे पूतदक्षम् पूतदक्षम् वरुणम् पूतदक्षमिति पूत
दक्षम् वरुणम् च दिशादशम् दिशादशमिति दिशादशम् धीरम् धृताचीम् धृताचीग्साधम् ता साधम् तेति साधम् ता दस्राः युवागावः युवागावसुताः सुता नासत्या नासत्या वृत्तवर्णैषः वृत्तवर्णैष इति वृत्तवर्णैषः आयातम् याताम् रुद्रवर्तनी रुद्रवर्तनी इति रुद्रवर्तनी विदद्यति यदि शरमा शरमा रुग्णम् रुग्णमद्रेः अद्रेर्महि महि पाचाः पाचः पूर्व्यम् सद्यः सद्यः कः तदिति कः अग्रम् नयत् नयत् सुपदि सुपद्यक्षराणाम् सुपदीति सुपदी अक्षराणामच्छारवम् रवम् प्रथमा प्रथमा जानति जानति गात् गादिति गात् नगिस्पसम् स्पशमवीदन् अवेदन्नन्यम् अन्यमस्मात् अस्माद्देश्वानरात् वैश्वानरात् पूरयेतारम् पुरयेतारमग्नेः पुरयेतारमिति पुरः एतारम् अग्नेरित्यग्नेः येनम् इमेनम् येनमवृधन् अवृधन्नमृताः अमृता अमर्त्यम् अमर्त्यम् वैश्वानरम् वैश्वानरम् क्षेत्राजित्याय क्षेत्राजित्याय देवाः क्षेत्रादित्यायेति क्षेत्राजित्याय देवा इति देवाः उग्राविघनिना विघनिना मृधाः विघनिनेति विघनिना मृधा इन्द्राग्नी इन्द्राग्निः हवामहे इन्द्राग्नी इति इन्द्राग्नी हवामह इति हवामहे प्राणाः नो मृळातः मृळात ईदृशे ईदृश इतीदृशे उपास्मै अस्मै गायता गायता नरः नरः पवमानाय पवमानायेन्दवे इन्दव इति इन्दवे अभिदेवान् देवान् इयक्षते इयक्षत इति यक्षते ये त्वा पाहिहत्ये अहिहत्ये मघवन् अभिहत्य इत्याहि हत्ये मघवन्नवर्धन् मघवन्निति मघवन् अवर्धन्ये ये साम्बरे साम्बरे हरिवः हरिवो ये हरिव इति हरिवः ये गयिष्टौ गयिष्टा इति गो इष्टौ ये त्वा त्वा नूनम् नूनमनुमदन्ति अनुमदन्ति विप्राः अनुमदन्तीत्यनुमदन्ति विप्राः पिब पिबेन्द्र इन्द्रसोमम् सोमां सगणः सगणो मरुद्भिः सगण इति स गणः मरुद्भिरिति मरुद्भिः जनिष्ठा उग्रः उग्रः सहसे सहसे तुराय तुराय मन्द्रः मन्द्रवोजिष्ठः ओजिष्ठो बहुलाभिमानः बहुलाभिमान इति बहुल अभिमानः अवर्धन्निन्द्रम् इन्द्रम् मरुताः मरुतश्चिते चिदत्र अत्र माता माता यत् यद्वीरम् वीरम् दधनत् दधनद्धनिष्ठा धनिष्ठेति धनिष्ठा आतु तूणाः न इन्द्रा इन्द्रवृत्रहन् वृत्रहन्नस्माकम् वृत्रहन्निति वृत्रहन् अस्माकमर्धम् अर्धमागहि आगहि गहीति गहि महान् महीभिः महीभिरूतिभिः ऊतिभिरित्योतिभिः त्वमिन्द्र इन्द्रप्रदोत्तिषु प्रदोत्तिष्वभि प्रदोत्तिष्विति प्रदोत्तिषु अभिविश्वाः विश्वा असि असि स्पृधाः स्पृध इति स्पृधाः अशस्तिः जनिताः अशस्तिहेत्यशस्तिः जनिता विश्वतो विश्वतोरसि
विश्वतोरिति विश्वतोः असि त्वं तन्तूर्य तूर्य तरिष्यतः तरिष्यत इति तरिष्यतः अनुते ते सूक्ष्मं सूक्ष्मं तुरयन्तं तुरयन्तमीयतुः ईयतु क्षोणी क्षोणी शिशुं क्षोणी इति क्षोणी शिशुन्ना न मातराः मातरेति मातराः विश्वास्ते ते स्पृथाः स्पृथस्मृतयन्त स्मृतयन्त मन्यवे मन्यवे वृत्रम् वृत्रयते यदिन्द्र इन्द्रतोर्वसी तोर्वसीति तोर्वसी अलब्धेभिः सवितः सवितः पायुभिः सवितरिति सवितः पायुभिष्वम् पायुभिरिति पायुभिः त्वां शिवेभिः शिवेभिरद्य अद्य परी पाहि पाहि नः नो गयम् गयमिति गयम् हिरण्यजिह्वस्तुमिताय हिरण्यजिह्व इति हिरण्यजिह्वः सुविताय नव्यासे नव्यासे रक्षा रक्षामाकीः मागन्नः नो अघसांसः अघसांस ईशत अघसांस इत्यघशांसः ईशतेति ईशत प्रवीरया वीरया शुचायः वीरयेति वीरया शुचायो दद्रिले दद्रिले वामध्वर्युभिः अध्वर्युभिर्मधुमन्तः अध्वर्युभिरित्यध्वर्युभिः मधुमन्तः सुतासाः मधुमन्त इति मधुमन्तः सुतास इति सुतासाः महावायो वायो नियुताः वायो इति वायो नियुतो याहि नियुत इति नियुताः याह्यच्छा अच्छा पिबा पिबा सुतस्य सुतस्यान्धसः अन्धसो मदाय मदायेति मदाय काव्ययो राजानेषु आजानेषु कृत्वा आजानेष्वित्या जानेषु कृत्वा दक्षस्य दक्षस्य दुरोणे द्रोण इति द्रोणे तिसादसा सधस्थे सधस्थः सधस्थ इति सधस्थे एत्या चिरश्चीनो वितातः वितातो रश्मिः वितात इति वितातः रश्मिरेषाम् येषामधः अधस्वीत् स्वितासीत् आसी उपरि उपरि स्वित् स्वितासीत् आसीदित्यासीत् रेतोधासन् रेतोधा इति रेतः धाः आसन्महिमानाः महिमान आसन् आसन् स्वधा स्वधा अवस्तात् अवस्तात् प्रयातिः प्रयातिः परस्तात् प्रयातिरिति प्रयातिः परस्तादिति परस्तात् आरोदसी रोदसी अवृणते रोदसी इति रोदसी अवृणता स्वाहा आस्वाः स्वर्महते महज्जातम् जातयते यदेनम् येनावसाः अपसो अधारयन् अधारयन्नित्यधारयन् सो अध्वराय अध्वराय परि परिणीयते नीयते कविः कविरत्याः अत्यो न वाजसातये वाजसातये च नोहितः वाजसातये इति वाजसातये च नोहित इति च नाः हितः वृत्रहन्तमा वृत्रहन्तमाया वृत्रहन्तमेति वृत्रहम् तमा या मन्दाना मन्दाना चेत् चिदागिरा आगिरा गिरेति गिरा आङ्गोषैरविवासतः आविवासत इत्या विवासतः उपानः नः सूनवाः
सूनभो गिराः गिरशृण्वन्तु शृण्वन्तमृतस्य अमृतस्य ये ययिति ये स्मृलीका भवन्तु स्मृलीका इति सुमृलीकाः भवन्तु नः नयिति नः ब्रह्माणि मे मतयाः मतयश्शं सां सुदासाः सुदासुष्माः सुष्मा इयत्ति इयत्ति प्रभृतः प्रभृतो मे प्रभृत इति प्रभृतः मे अद्रीः अद्रिदित्यद्रीः आशासते शासते प्रति प्रतिहर्यन्ति हर्यन्त्युक्था उक्थे मा इमा हरी हरी वहतः हरी हरी महतस्ता तानाः नो अच्छ अच्छेत्यच्छ अनुत्तमाते आवे ते मघवन् मघवन्नकीः मघवन्निति मघवन् न किन्नो न त्वावान् त्वावाम् अस्ति त्वावानिति त्वावान् अस्ति देवताः देवता विदानः विदान इति विदानः जायमानः जायमानो नशते नशते न जातः जातो यानि करिष्या कृणिहि कृणिहि प्रवृद्धा प्रवृद्धेति प्रवृद्धा तदिति इदा आसा आसभुवनेषु भुवनेषु ज्येष्ठम् ज्येष्ठं यताः यतो जज्ञे यज्ञ उग्रः उग्रस्त्वेष नृम्नः त्वेष नृम्न इति त्वेष नृम्नः सद्यो यज्ञानः यज्ञानो निरीणाति क्रीणाति शत्रून् शत्रूननु अनुयम् यम् विश्वे विश्वे मदन्ति मदन्त्युमाः ओमा इत्युमाः इमा उत्त्वा ऊमयद्योम् ता पुरुवसो पुरुवसो गिराः पुरुवसो इति पुरुवसो गिरो वर्धन्तु वर्धन्तु याः या मम ममेति मम पावकवर्णाः शुचायः पावकवर्णा इति पावकवर्णाः शुचायो विपश्चिताः विपश्चितोऽभि विपश्चित इति विपः चिताः अभिस्तोमैः स्तोमैरनुषत अनुषतेत्यनुषत यस्यायम् अयम् विश्वाः विश्व आर्याः आर्यो दासाः दासस्येवधिपाः सेवधिपा अरिः सेवधिपा इति सेवधिपाः अरिरित्यरिः चिदश्चित् चिदर्ये अर्ये ऋषमे ऋषमे पवीरवि पवीरविदुभ्या दुभ्येत् इत्सः सो अज्यते अज्यते रयिः रयिरिति रयिः अयाम् सहस्रम् सहस्रमृषीभिः ऋषीभिः सहस्कृतः ऋषिभिरिषिभिः सहस्कृतः समुद्र एव सहस्कृत इति सहाः कृतः समुद्र एव पप्रथे समुद्र इवेति समुद्रः इव पप्रथ इति पप्रथे सत्यः सः सोऽस्य अस्य महिमा महिमा गृणे गृणे शवाः शवो यज्ञेषु यज्ञेषु विप्रराज्ये विप्रराज्य इति विप्रराज्ये ओ जाग्रतः जाग्रतो दूरम् दूरमुदैति उदैति दैवम् उदैति चित् ऐति दैवम् तत् तदो सुप्तस्य ऊन्वित्योऽहम् सुप्तस्य तथा तथैव एवैति एतीत्येति दूरङ्गमम् ज्योतिषाम् दूरङ्गममिति दूरम् गमम् ज्योतिषाम् ज्योतिः ज्योतिरेकम् एकम् तत् अन्मे मे मनाः मनः शिवसङ्कल्पम् शिवसङ्कल्पमस्तु
शिव संकल्पमिति शिव संकल्पम् अस्तित्यस्तु पितन्नो नस्तोषम् स्तोषम् महः महो धर्माणम् धर्माणम् तवीषीम् तवीषीमिति तवीषीम् यस्य त्रितः त्रितोऽपि योजसा ओजसा वृत्रम् वृत्रम् विपर्वम् विपर्वमर्दयत् विपर्वमिति विपर्वम् अर्दयदित्यर्दयत् अन्वित् इदनुमते अनुमते त्वम् अनुमत इत्यनुमते त्वम् मन्यासि मन्यासीशम् शञ्च च नः नस्कृधि कृधीति कृधि कत्वे दक्षाहाय दक्षाहाय नः नो हिनो हिनुप्रा प्रणाः न आयोग्रेषि आयोग्रेषि तारिषः तारिष इति तारिषः सिनीवालि पृथुष्टुके पृथुष्टुके या पृथुस्तुक इति पृथुस्तुके या देवानाम् देवानामसि असि स्वसा स्वसेति स्वसा युषस्व हव्यम् हव्यमाहूतम् आहूतम् प्रजाम् आहूतमित्या हूतम् प्रजाम् देवि प्रजामिति प्रजाम् देवि दिदिद्धि दिदिद्धिनः नयितेनः पञ्च नद्याः नद्यः सरस्वतीम् सरस्वतीमपि अपि यन्ति यन्ति सस्रोतसः सस्रोतस इति स्रोतसः सरस्वती तु पञ्चधा पञ्चधासो सो देशे सो इति सो देशे भावते अभवत्सरित् सरिदिति सरित् त्वमग्ने अग्ने प्रथमः प्रथमो अङ्गीराः अङ्गीरा ऋषिः ऋषिर्देवः देवो देवानाम् देवानामभवः अभवः शिवः शिवस्तखाः सखेति सखाः तरौ व्रते व्रते कवयाः कवयो विद्मनापसः विद्मनापसो जायन्त विद्मनापस इति विद्मनापसः अजायन्त मरुताः मरुतो भ्राजदृष्टयः भ्राजदृष्टय इति भ्राजत् दृष्टयः त्वन्नाः नो अग्ने अग्ने तव तव देव देववायुभिः वायुभिर्मघोनाः वायुभिरिति वायुभिः मघोनो रक्ष रक्षतन्वाः तन्वश्च च वन्द्या वन्द्येति वन्द्या त्राता तोकस्य तोकस्य तनये तनये गवाम् गवामसि अस्य निमेषम् अनिमेषाम् रक्षमाणः अनिमेषमित्यनिमेषम् रक्षमाणस्तव तवौ व्रते व्रतैतु व्रते उत्तानायामव अवभरा भरा चिकित्वान् चिकित्वान् सद्यः सद्य प्रवीता प्रवीता वृषाणम् प्रवीतेति प्रवीता वृषाणम् जजाना जजानेति जजाना अरुषस्तु पोरुषत् अरुषस्तु वैत्यरुषस्तूपः ऋषादस्य अस्य पाजाः पाज इलायाः इलायास्पुत्रः पुत्रो वयुने वयुने जनिष्ठा अजनिष्ठेत्यजनिष्ठा इलायास्त्वा त्वा परे परे वयम् वयन्नाभाः नाभाः पृथिव्याः पृथिव्या अधि अधीत्यधि जातवेदोनी जातवेद इति जात वेदः निधीमहि धीमह्यग्ने अग्ने हव्याय हव्याय वोल्हवे वोल्हव इति वोल्हवे प्रमन्महे मन्महे सवसानाय सवसानाय सूषम् सूषमाङ्गूषम् आङ्गूषम् गिर्वानसे गिर्वानसे अङ्गिरस्वत् अङ्गिरस्वदित्यङ्गिरस्वत् सुवृक्तिभिस्तुवते सुवृक्तिभिरिति सुवृक्तिभिः स्तुवतरिग्मियाय
ऋग्मियायाचामा अचामार्कम् अर्कम् नरे नरे विश्रुताय विश्रुतायेति विश्रुताय प्रवाह ॐ महे महे महि महि नमः नमो भरध्वम् भरध्वमाङ्गूष्यम् आङ्गूष्याम् सवसानाय सवसानाय साम सामेति साम एनानः नः पूर्वे पूर्वे पितराः पितरः पदज्ञाः पदज्ञा अर्चन्तः पदज्ञा इति पदज्ञाः अर्चन्तो अङ्गीरसः अङ्गीरसो गाः गा अविन्दन् अविन्दन्नित्यविन्दन् इच्छन्ति त्वा सोम्यासाः सोम्यासस्सखायः सखाय शृण्वन्ति शृण्वन्ति सोमम् सोमम् दधाति दधाति प्रयाज्ञेसि प्रयाज्ञेसीति प्रयाज्ञेसि तिरिक्षन्ते अभिषस्तिम् अभिषस्तिम् जनानाम् अभिषस्तिमित्यभिषस्तिम् जनानामिन्द्र इन्द्रत्वत् त्वदाकः आकः कश्चन च न हि प्रकेतः प्रकेत इति प्रकेतः न ते ते दूरे दूरे परमा परमा चेत् चिद्रजा अग्नेसि रजाग्रस्यातु पातु तु प्रयाहि याहि हरिवः हरिवो हरिभ्याम् हरिव इति हरिवः हरिभ्यामिति हरिभ्याम् स्थिराय वृष्णे वृष्णे सवना सवना कृता क्रेमा इमा युक्ताः युक्ता ग्रावाणः ग्रावाणः समिधाने समिधाने अग्नौ समिधान इति संविधाने अग्ना इत्यग्नौ अषायुहल्युत्सु युत्सु प्रतानासु युत्स्विति युत्सु प्रतानासु पप्रिम् पप्रिग्स्पर्षाम् स्पर्षामप्साम् स्वस्सामिति स्वः साम् अप्साम् मृजनस्य मृजनस्य गोपाम् गोपामिति गोपाम् भरेषु जाग्नसु क्षितिम् भरेषु जामिति भरेषु जाम् सुक्षितिम् सुश्रवासम् सुक्षितिमिति सुक्षितिम् सुश्रवासम् जयन्तम् सुश्रवासमिति सुश्रवासम् जयन्तम् त्वाम् त्वामनो अननो मदेव मदेव सोमा सोमेति सोमा सोमो धेनुम् धेनून् सोमाः सोमो अर्वन्तम् अर्वन्तमासुम् आसूम् सोमाः सोमो वीरम् वीरम् कर्मण्यम् कर्मण्यम् ददाति ददातीति ददाति सादन्यम् विदध्यम् तदन्यमिति सदन्यम् विदध्याम् सभेयम् सभेयम् पितृश्रवाणम् पितृश्रवाणय्यः पितृश्रवाणमिति पितृश्रवाणम् यो ददासत् ददासदस्मै अस्मा इत्यस्मै त्वमिमाः इमा ओषधीः ओषधीः सोम सोमविश्वाः विश्वास्त्वम् त्वमपः अवो अजनयः अजनयस्त्वम् त्वम् गाः गा इति गाः त्वमाततन्था आततन्था ततन्थोरु उर्वन्तरिक्षम् अन्तरिक्षम् त्वम् त्वम् ज्योतिषा ज्योतिषा वितमाः तमो ववर्थ ववर्थेति ववर्थ देवेन नः नो मनसा मनसा देव देवसोमा सोमरायः रायो भागम् भागाम् सहसावन् सहसावन्नभि सहसावन्निति सहसा वन् अभियुध्य युध्येति युध्य मा त्वा त्वातनते आतनते तनधीशीषे ईशीषे वीर्यस्य वीर्यस्योभयेभ्यः उभयेभ्यः प्रा प्रचिकित्सा चिकित्सा गयुष्टौ
प्रयिष्टा इति गो इष्टौ अष्टौ वि व्यक्षते अक्षत्रकुभाः ककुभः पृथिव्याः पृथिव्या स्त्री त्रिधन्व धन्वयोजना योजना सप्त सप्त सिन्धून् सिन्धूनिति सिन्धून् हिरण्याक्षः सविता हिरण्याक्ष इति हिरण्य अक्षः सविता देवः देव आगात् आगात् अगाद्दधते दधद्रत्ना रत्ना दासुषे दासुषे वार्याणि पार्याणीति वार्याणि हिरण्यपाणिः सविता हिरण्यपाणिरिति हिरण्यपाणिः सविता विचर्षणिः विचर्षणिरुभे विचर्षणिरिति विचर्षणिः उभे द्यावा पृथिवी उभे इत्युभे द्यावा पृथिवी अन्तः द्यावा पृथिवी इति द्यावा पृथिवी अन्तरीयते ईयत इतीयते अपामीवाम् अमीवाम् बाधते बाधते वेति वेति सूर्यम् सूर्यमभि अभिकृष्णेन कृष्णेन रजसा रजसाद्याम् या वृणोति शृणोतीत्यवृणोति हिरण्यहस्तो असूरः हिरण्यहस्त इति हिरण्यहस्तः असूरः सुनीथः सुनीथः सुमृळीकः सुनीथ इति सुनीथः सुमृळीकस्तवान् सुमृळीक इति सुमृळीकः स्ववान् यातु स्ववानिति स्ववान् यात्वर्वाम् अर्वामित्यर्वाम् अपसेधम् रक्षसाः अपसेधन्नित्यपसेधम् रक्षसो यातुधानाम् यातुधानामस्तात् यातुधानानिति यातुधानाम् अस्ताद्देवः देवप्रतिदोषम् प्रतिदोषम् गृह्णानः प्रतिदोषमिति प्रतिदोषम् गृणान इति गृणानः एते ते पन्थाः पन्थाः सवितः सवितः पूर्व्यासाः सवितरिति सवितः पूर्व्यासो रेणवाः अरेणवः सुकृताः सुकृता अन्तरिक्षे सुकृता इति सुकृताः अन्तरिक्ष इत्यन्तरिक्षे ते भिन्नः नो अद्य अद्य पथिभिः पथिभिः सुगेभिः पथिभिरिति पथिभिः सुगेभिः रक्षा सुगेभिरिति सुगेभिः रक्षा च नः नो अधि अधीत च ब्रूहि ब्रूहि देव देवेति देव उभा पीबलम् पिबतमश्विना अश्विनो भा उभानाः नः शर्म शर्म यच्छतम् यच्छतमिति यच्छतम् अविद्रियाभिदूतिभिः ऊतिभिरित्यूतिभिः आप्नस्वतीमश्विना अश्विना वाचम् वाचमस्मे अस्मे कृतम् अस्मे इत्यस्मे कृतम् नाः नो दस्रा दस्रा वृषणा वृषणा मनीषाम् मनीषामिति मनीषाम् अद्योत्येवासे अवासे नि निह्वाये वये वां वृधे वृधे च स नः नो भवतम् भवतम् वाजसातौ वाजसाता इति वाजसातौ द्युभिरक्तुभिः द्युभिरिति द्योभिः रक्तुभिः परि अक्तुभिरित्यक्तुभिः परीपातम् पातमस्मान् अस्मानरिष्टेभिः अरिष्टेभिरश्विना अश्विना सौभागेभिः सौभागेभिरिति सौभागेभिः आरात्रि रात्रिपार्थिवम् पार्थिवाम् रजाः रजः पितुः पितुरप्रायि अप्रायि धामभिः धामभिरिति धामभिः दिवः सदा अग्नसि सदा अग्नसि बृहती बृहतीवि वितिष्ठसे तिष्ठस आत्तेषम् आत्तेषम् तेषम् वर्तते वर्तते तमाः तम इति तमाः उषस्तत् तच्चित्रम्
चित्रमाभर आभर धरास्मभ्यम् अस्मभ्यम् वाजिनीवतीति वाजिनीवती येन तोकम् तोकम् च तनयम् तनयम् च धामहे धामह इति धामहे प्रातज्जितम् भगम् प्रातज्जितमिति प्रातः जितम् भगमुग्रम् उग्राम् हुवेम हुवेम वयम् वयम् पुत्रम् पुत्रमदीतेः अदीतेर्यः यो विधत्ता विधत्तेति विधत्ता आग्रश्चित् चिद्यम् यम् मन्यमानः मन्यमानस्तुरः तुरश्चित् चिद्राजा राजाचित् चिद्यम् यम् भगम् भगम् भक्षि भक्षीति इत्याह आहेत्याह पूषन्तव तव व्रते व्रते वयम् वयम् न दरिष्येम दृश्येम कदा कदा च न चनेति च न स्तोतारस्ते त इह इह स्मसि स्मसीति स्मसि पथस्पथः परीपतिम् पथः पथ इति पथः पाथः परीपतिम् वचस्या परीपतिमिति परीपतिम् वचस्या कामेन कामेन कृतः कृतो अभि अभ्यानटे आनलर्कम् अर्कमित्यर्कम् सनाः मोरासते रासच्छुरुधाः शुरुधश्चन्द्राग्राः चन्द्राग्राधियम् धियम् चन्द्राग्रा इति चन्द्र अग्राः धियम् धियाम् शीषधाति धियम् धियमिति धियम् धियम् शीषधाति प्रा शीषधातीति शीषधाति प्रपूषा पूषेति पूषा त्रीणि पदा पदादि विचक्रमे चक्रमे विष्णोः विष्णुर्गोपाः गोपा अदाभ्यः अदाभ्य इत्यदाभ्यः अतो धर्माणि धर्माणि धारयन् धारयन्निति धारयन् तद्विप्रासः विप्रासो विपन्यवाः विपन्यवो जागृवाग्रेशाः जागृवाग्रेशस्सम् जागृवाग्रेश इति जागृवाग्रेशाः समिन्धते इन्धत इति इन्धते विष्णोर्यत् यत्परमम् परमम् पदम् पदमिति पदम् घृतवती भुवनानाम् घृतवती इति घृतवती भुवनानामभिश्रिया अभिश्रियोर्वि अभिश्रियेत्यभिश्रिया उर्वी पृथ्वी उर्वी इत्युर्वी पृथ्वी मधुदुघे पृथ्वी इति पृथ्वी मधुदुघे सुपेशसा मधुदुघे इति मधुदुघे सुपेशसेतेषु पेशसा द्यावा पृथिवी वरुणस्य द्यावा पृथिवी इति द्यावा पृथिवी वरुणस्य धर्माणा धर्माणाविष्काभिते विष्काभिते अजरे विष्काभिते इति विष्काभिते अजरे भूरिरेतसा अजरे इत्यजरे भूरिरेतसेति भूरि रेतसा येनाः न सपत्नाः सपत्ना अपा सपत्ना इति स पत्नाः अपरे ते भवन्तु भवन्तिन्द्राग्निभ्याम् इन्द्राग्निभ्यामव इन्द्राग्निभ्यामिति इन्द्राग्निभ्याम् अव बाधामहे बाधामहे तानि तानिति तानि प्रसवो रुद्राः रुद्रादित्याः आदित्यावोपरिस्पृशम् उपरिस्पृशम् मा उपरिस्पृशमित्योपरि स्पृशम् मोग्रम् उग्रम् चेत्तारम् चेत्तारमधिराजम् अधिराजमक्रन् अधिराजमित्यधि राजम् अक्रन्नित्यक्रन् आनासत्या नासत्या त्रिभिः त्रिभिरेकादशैः त्रिभिरिति त्रिभिः एकादशैरिह इह देवेभिः
దేవేభిర్యాతం యాతం మధుపేయం మధుపేయమశ్వినా మధుపేయమితి మధు పేయం అశ్వినేత్యశ్వినా ప్రాయో ఆయుస్తారిష్టం తారిష్టం నిహి నీలపాగ్నేసి ప్రపాగ్నేసి వృక్షతం వృక్షతాం సేధతం సేధతం దేశాః దేశో భవతం భవతాం సచాభువాః సచాభువేతి సచాభువాః ఏషవాః వస్తోమాః స్తోమో మరుతః మరుత ఇయం ఇయం గీః గీర్మాంధార్యస్య మాంధార్యస్య మాన్యస్య మాన్యస్య కారోః కారోరితి కారోః ఏషా ఇషాయాసియష్టా యాసియష్ట తన్వే తన్వే వయాం వయాం విద్యామ విద్యామేషం ఇషం వృజనం వృజనం జీరదానం జీరదానమితి జీరదానం సహస్తోమా సహఛందస సహస్తోమా ఇతి సహ స్తోమా సహఛందస ఆవృతాః సహఛందస ఇతి సహ ఛందస ఆవృతః సహ ప్రామాః ఆవృత ఇత్యా వృతాః సహ ప్రామాషాయః సహ ప్రామా ఇతి సహ ప్రామాః ఋషాయః సప్త సప్త దేవ్యాః దేవ్యా ఇతి దేవ్యాః పూర్వేషాం పంథాం పంథామనుదృశ్య అనుదృశ్య ధీరాః అనుదృశ్యేత్యనుదృశ్య ధీరాః అన్వారేభిరే అన్వారేభిరే రక్షాః అన్వారేభిర ఇత్యను ఆలేభిరే తథ్యో న రశ్మీన్ రశ్మీతి రశ్మీన్ ఆయుష్యం వర్చస్యం వర్చస్యాం రాయః రాయస్కోషం కోషమోద్భీదం ప్రోద్భీదమిత్యోద్భీదం ఇదాం హిరణ్యం హిరణ్యం వర్చస్వద్ వర్చస్వజైత్రాయ జైత్రాయావీశతాత్ ఆవీశతాత్ విశతాదుమాం ఊన్యిత్యోం మామితి మాం నతత్ తద్రక్షాగ్నేసి రక్షాగ్నేసి నపీశాచాః పిశాచాస్తరంతి తరంతి దేవానాం దేవానామోజాః ఓజ ప్రథమజం ప్రథమజాం హి ప్రథమజమితి ప్రథమజం హేతత్ ఏతదిత్యేతత్ యో విభర్తి విభర్తి దాక్షాయణం దాక్షాయణాం హిరణ్యం హిరణ్యాం సహ స దేవేషు దేవేషు కృణుతే కృణుతే దీర్ఘం దీర్ఘమాయుః ఆయుస్సహ సమానుష్యేషు మనుష్యేషు కృణుతే కృణుతే దీర్ఘం దీర్ఘమాయుః ఆయురిత్యాయుః యదావధ్రన్ ఆవధ్రన్ అవధ్రన్ దాక్షాయణాః దాక్షాయణా హిరణ్యం హిరణ్యాం శతానీకాయ శతానీకాయ సుమనస్యమానాః శతానీకాయేతి శత అనీకాయ సుమనస్యమానాయితి సుమనస్యమానాః తన్మే మాబధ్నామి ఆబధ్నామి బధ్నామి శతసారదాయ శతసారదాయాయుష్మాన్ శతసారదాయేతి శత సారదాయ ఆయుష్మాన్ జరదష్టిః జరదష్టిర్యథా జరదష్టిరిది జరద్ అష్టి యథాసం అసమిత్యసం ఉతమాః నోభిః అహిర్బుధ్న్యాః బుధ్న్యః శృణోత్ శృణోత్ త్వజః అజయేకపాత్ ఏకపాత్ పృథివీ ఏకపాదిత్యేక పాద్ పృథివీ సముద్ర సముద్ర ఇతి సముద్ర విశ్వే దేవాః దేవారితావృధాః ఋతావృధో హువానాః ఋతవృధ ఇత్యేత వృధాః హువానాస్తుతాః స్తుతా మంత్రాః మంత్రాః కవిశస్తాః కవిశస్తావంతో
कविसस्ता इति कविसस्ताः अवन्तित्यावन्तो इमा गिराः गिरा आदित्येभ्यः आदित्येभ्यो घृतस्नुः घृतस्नुः सनात् घृतस्नुरिति घृतस्नुः सनाद्राजभ्यः राजभ्यो जुह्वा राजभ्ययिति राजभ्यः जुह्वा जुहोमि जुहोमीति जुहोमि शृणोतु मित्रः मित्रो अर्यमा अर्यमा भगाः भगो नः नस्त्विजातः त्विजातो वरुणः त्विजात इति त्विजातः वरुणो दक्षाः दक्षो आंसाः आंस इत्यांसाः सप्तऋषयः ऋषयः प्रतीहिताः प्रतीहिताः शरीरे प्रतीहिता इति प्रतीहिताः शरीरे सप्त सप्त रक्षन्ति रक्षन्ति सदम् सदमप्रामादम् अप्रामादमित्यप्रामादम् सप्तापाः आपस्वपातः स्वपातो लोकम् लोकमीयुः ईयस्तत्र तत्र जागृतः जागृतो अस्वप्नजौ अस्वप्नजौ सत्र सदौ अस्वप्नजा इत्यस्वप्नजौ सत्र सदौ च सत्र सदा इति सत्र सदौ च देवौ देवा इति देवौ उत्तिष्ठ तिष्ठ ब्रह्मणः ब्रह्मणस्पते पते देवयन्ताः देवयन्तस्त्वा देवयन्त इति देवयन्ताः त्वे महे ईमह इति ईमहे उपप्रयन्तो यन्तु मरुताः मरुतः सुदानवः सुदानव इन्द्र सुदानव इति सुदानवः इन्द्रप्रासुः प्रासूर्भव भवास च सचेति स च प्रनूनम् नूनम् ब्रह्मणः ब्रह्मणस्पतिः पतिर्मन्त्रम् मन्त्रम् वदति वदत्युक्षम् मुख्यमित्युक्षम् यस्मिन्निन्द्राः इन्द्रो वरुणः वरुणो मित्रः मित्रो अर्यमा अर्यमा देवाः देवा ओका अग्नसि ओका अग्नसि चक्रिरे चक्रिर इति चक्रिरे ब्रह्मणस्पते पते त्वम् त्वमस्य अन्त्ययन्ता यन्ता सूक्तस्य सूक्तस्य बोधि सूक्तस्येति सुक्तस्य बोधितनायम् तनायम् च जिन्वा जिन्वेति जिन्वा विश्वम् तत् तद्भद्रम् भद्रयते यदवन्ति अवन्ति देवाः देवा बृहत् बृहद्वदेव पदेव विदधे विदधे सुवीराः सुवीरा इति सुवीराः ॐ ॐ विश्वानि देवा देवसवितः सवितद्दुरितानि दुरितानि परा दुरितानीति दुः इतानि परासुवा सुवेति सुवा यद्भद्रम् भद्रम् तत् तन्नाः न आसुवा आसुवा सुवेति सुवा विभक्ताराम् हवामहे विभक्तारमिति विभक्तारम् हवामहे वसोः वसोश्चित्रस्य चित्रस्य राधसः राधस इति राधसः सवितारम् नृचक्षसम् नृचक्षसमिति नृचक्षसम् ब्रह्मणे ब्राह्मणम् ब्राह्मणम् क्षत्राय क्षत्राय राजन्यम् राजन्यम् मरुद्भ्याः मरुद्भ्यो वैश्यम् मरुद्भ्यैति मरुद्भ्याः वैश्यम् तपासे तपासे शूद्रम् शूद्रम् तमासे तमासे तस्कारम् तस्कारम् नारकाय नारकाय वीरहणम् वीरहणम् पाप्मने वीरहनमिति वीरहनम् पाप्मने क्लीबम् क्लीबमाक्रयायी आक्रयाया अयोगूम् आक्रयाया इत्याह क्रयायी अयोगूम् कामाय कामाय बुभ्रश्चरूम्
उग्रश्चलोमतिकृष्टाय अतिकृष्टाय मागधम् अतिकृष्टायेत्यति कृष्टाय मागधमिति मागधम् नृत्ताय सूतम् सूतम् गीताय गीताय शैलूषम् शैलूषम् धर्माय धर्माय सभाचरम् सभाचरम् नरिष्ठायै सभाचरमिति सभाचरम् नरिष्ठायै भीमलम् भीमलम् नर्माय नर्माय रेभम् रेभाम् हसाय हसाय कारीम् कारीमानन्दाय आनन्दाय स्त्रीशखम् स्त्रीशखायेत्याह नन्दाय स्त्रीशखम् प्रमदे स्त्रीसखमिति स्त्रीसखम् प्रमदे कुमारीपुत्रम् प्रमद इति प्रमदे कुमारीपुत्रम् मेधायी कुमारीपुत्रमिति कुमारीपुत्रम् मेधायी रथकारम् रथकारम् धैर्याय रथकारमिति रसकारम् धैर्याय तक्षाणम् तक्षाणमिति तक्षाणम् तपसे कौलालम् कौलालम् मायायै मायायै कर्मारम् कर्माराम् रूपाय रूपाय मणिकारम् मणिकाराम् शुभे मणिकारमिति मणिकारम् शुभे वपम् वपाम् सरव्याहायै सरव्याहायायिषुकारम् इषुकाराम् हेत्यै इषुकारमिति इषुकारम् हेत्ये धनुष्कारम् धनुष्कारम् कर्मणे धनुःकारमिति धनुः कारम् कर्मणे जाकारम् जाकारम् दिष्टाय जाकारमिति जाकारम् दिष्टाय रज्जुसर्जम् रज्जुसर्जम् मृत्यवे रज्जुसर्जमिति रज्जुसर्जम् मृत्यवे मृगयुम् मृगयुमन्तकाय मृगयुमिति मृगयुम् अन्तकाय स्वनिनम् स्वनिनमिति स्वनिनम् रलेभ्यः पौञ्जिष्टम् पौञ्जिष्टमृक्षीकाभ्यः ऋक्षीकाभ्यो नैषादम् नैषादम् पुरुषव्याघ्राय नैषादमिति नैषादम् पुरुषव्याघ्राय दुर्वदम् पुरुषव्याघ्रायेति पुरुष व्याघ्राय दुर्मदम् गन्धर्वाप्सरोभ्याः दुर्मदमिति दुःमदम् गन्धर्वाप्सरोभ्यो व्रात्यम् गन्धर्वाप्सरोभ्यैति गन्धर्वाप्सरः भ्याः व्रात्यम् प्रयुग्भ्याः प्रयुग्भ्य उन्मत्तम् प्रयुग्भ्यैति प्रयुग्भ्याः उन्मत्ताम् सर्पदेव जनेभ्याः उन्मत्तमित्युन्मत्तम् सर्पदेवजनेभ्यो प्रतिपदम् सर्पदेवजनेभ्यैति सर्पदेवजनेभ्याः अप्रातिपदमयेभ्यः अप्रातिपदमित्यप्रातिपदम् अयेभ्यः कितवम् कितवमीर्यतायै ईर्यताय अकीतवम् अकीतवम् पिशाचेभ्यः पिशाचेभ्यो विदलकारीम् विदलकारीयात् धानेभ्यः विदलकारीमिति विदलकारीम् यातु धानेभ्यः कण्टकीकारीम् यातु धानेभ्यैति यातु धानेभ्यः कण्टकीकारीमिति कण्टकीकारीम् सन्धये जारम् सन्धय इति सन्धये जारम् गेहाय गेहायोपपतिम् उपपतिमार्त्यै उपपतिमित्युपपतिम् आर्त्यै परिमित्तम् आर्त्यायित्या वृत्त्यै परिमित्तम् निर्वृत्त्यै परिमित्तमिति परिमित्तम् निर्वृत्त्यै परिविधानम् निर्वृत्यायिति निः वृत्त्यै परिविधानमराध्यै परिविधानमिति परिविधानम् अराध्या येदिदिषुपतिम् येदिदिषुपतिम् निष्कृत्यै येदिदिषुपतिमित्येदिदिषुः पतिम् निष्कृत्यै वेशस्कारीम् निष्कृत्यायिति निः कृत्यै वेशस्कारी ज्ञेसम् ज्ञानाय वेशःकारीमिति वेशः कारीम् संज्ञानाय स्मरकारीम् संज्ञानायेति संज्ञानाय स्मरकारीयम् प्रकामोऽद्याय
स्मरकारीमिति स्मर कारीम् प्रकामोद्यायोपसदम् प्रकामोद्यायेति प्रकाम उद्याय उपसदम् वर्णाय उपसदमित्योपसदम् वर्णायानुरुधम् अनुरुधम् बलाय अनुरुधमित्यनुरुधम् बलायोपदाम् उपदामित्योपदाम् उत्सादेभ्यः कुब्जम् उत्सादेभ्य इत्योत् सादेभ्यः कुब्जम् प्रमुदे प्रमुदे वामनम् प्रमुद इति प्रमुदे वामनम् द्वाभ्यः द्वाभ्यः रामम् द्वाभ्य इति द्वाभ्यः सामग्रस्वप्नाय स्वप्नायान्धम् अन्धमधर्माय अधर्माय बधिरम् बधिरम् पवित्राय पवित्राय भिषजम् भिषजम् प्रज्ञानाय प्रज्ञानाय नक्षत्रदर्शम् प्रज्ञानायेति प्रज्ञानाय नक्षत्रदर्शमाः शिक्षायै नक्षत्रदर्शमिति नक्षत्रदर्शम् आशिक्षायै प्रश्निनम् आशिक्षायायित्याः शिक्षायै प्रश्निनमुपशिक्षायै उपशिक्षाया अभिप्रश्निनम् उपशिक्षायायित्युपशिक्षायै अभिप्रश्निनम् मर्यादायै अभिप्रश्निनमित्यधि प्रश्निनम् मर्यादायै प्रश्नविभागम् प्रश्नविभागमिति प्रश्न विभागम् अन्मेभ्यो हस्तिपम् हस्तिपम् जवाय हस्तिपमिति हस्तिपम् जवाय अश्वपम् अश्वपम् पुष्ट्यै अश्वपमित्यश्वपम् पुष्ट्यै गोपालम् गोपालम् वीर्याय गोपालमिति गोपालम् वीर्याय विपालम् अविपालम् तेजसे अविपालमित्यभि पालम् तेजसेजपालम् अजपालमिलायै अजपालमित्यज पालम् इलायै कीनाशम् कीनाशम् कीलालाय कीलालाय सुराकारम् सुराकारम् भद्राय सुराकारमिति सुराकारम् भद्राय गृहपम् गृहवग्रश्रेयसे गृहपमिति गृहपम् श्रेयसे वित्तधम् वित्तधमाध्यक्षाय वित्तधमिति वित्तधम् आध्यक्षाय निक्षत्तारम् आध्यक्षायेत्यादि पक्षाय अनुक्षत्तारमित्यनुक्षत्तारम् वायी दार्वाहारम् दार्वाहारम् प्रभायी दार्वाहारमिति दारु आहारम् प्रभाया अग्नेघम् प्रभाया इति प्रभायी अग्नेघम् रध्नस्य अग्नेघमित्यग्नि एघम् रध्नस्य विष्टपाय विष्टपायाभिषेक्तारम् अभिषेक्तारम् वरिष्ठाय अभिषेक्तारमित्यभिषेक्तारम् वरिष्ठाय नाकाय नाकाय परिवेष्टारम् परिवेष्टारम् देवलोकाय परिवेष्टारमिति परिवेष्टारम् देवलोकाय पेषितारम् देवलोकायेति देव लोकाय पेषितारम् मनुष्यलोकाय मनुष्यलोकाय प्रकरितारम् मनुष्यलोकायेति मनुष्यलोकाय प्रकरितारम् सर्वेभ्यः प्रकरितारमिति प्रकरितारम् सर्वेभ्यो लोकेभ्यः लोकेभ्य उपसेक्तारम् उपसेक्तारमवारित्ये उपसेक्तारमित्युपसेक्तारम् अवारित्ये वधाय अवारित्यायित्यवृत्ति वधायोपमन्थितारम् उपमन्थितारम् मेधाय उपमन्थितारमित्युपमन्थितारम् मेधाय वासःपल्पूलीम् वासःपल्पूलीम् प्रकामाय वासःपल्पूलीमिति वासः पल्पूलीम् प्रकामाय रजयित्रीम् प्रकामायेति प्रकामाय रजयित्रीमिति रजयित्रीम् हृदयेस्तेन हृदयम् तेन हृदयम् वैराहत्याय स्तेन हृदयमिति स्तेन हृदयम्
वैराहत्याय पिशूनम् वैराहत्यायेति वैराहत्याय पिशूनम् विविक्त्यै विविक्त्यै क्षत्तारम् विविक्त्यायिति विविक्त्यै क्षत्तारमौपद्रष्ट्याय औपद्रष्ट्यायानुक्षत्तारम् औपद्रष्ट्यायेत्यौपद्रष्ट्याय अनुक्षत्तारम् बलाय अनुक्षत्तारमित्यनुक्षत्तारम् बलायानुचरम् अनुचरम् भूम्ने अनुचरमित्यनुचरम् भूम्ने परिष्कन्दम् परिष्कन्दम् प्रियाय परिष्कन्दमिति परिष्कन्दम् प्रियाय प्रियवादिनम् प्रियवादिनमरिष्ट्यै प्रियवादिनमिति प्रियवादिनम् अरिष्ट्याश्वसादम् अश्वसादग्रस्वर्गाय अश्वसादमित्यश्वसादम् स्वर्गाय लोकाय स्वर्गायेति स्वः गाय लोकाय भागदुःखम् भागदुःखम् वरिष्ठाय भागदुःखमिति भागदुःखम् वरिष्ठाय नाकाय नाकाय परिवेष्टारम् परिवेष्टारमिति परिवेष्टारम्